ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र रक्ताद्यर्थकप्रकरणं पठन्तः स्मः। तद्धितेषु रक्ताद्यर्थकप्रकरणम्। अस्य प्रकरणस्य अस्माकं क्रमे 24 पाठः गतपाठः प्रवृत्तः। तस्मिन् 24 पाठे वयं तत्र प्रोक्ताल्लुक् इति सूत्रस्थं विचारं तत्र सम्पन्नतां प्रति नीतवन्तः। पाणिनीयः इति रूपद्वयसाधनेन। किञ्च तत्र णिक्षत्रियार्षयितो योनिरुगणियोः इति सूत्रस्थः विचारः अपि सम्पन्नः अभूत्। अपि च तत्र अस्माभिः नाम पाणिनि इत्यस्मिन् रूपे तत्र गोत्रप्रत्ययान्तात् पाणिना इति अकारान्तात् युव प्रत्ययः अर्थात युवापत्यार्थकः प्रत्ययः यः विहितः अत इञ इत्यनेन तस्य तु णिक्षत्रियार्षयितो योनिरुगणियोः इत्यनेन लोपः न भवति। तत्र ग्रन्थकृता तावत् या युक्तिः आश्रिता नाम प्रकृते णिक्षत्रियार्षयितो इत्यत्र आर्ष इत्यनेन प्रतिपदोक्तः एव ऋष्यणग्राह्यः, लाक्षणिकः ऋष्यण तु नैव ग्राह्यः इति अर्थात् तत्र ऋष्यन्धकवृष्णिकुरुभ्यश्च इत्यनेन विहितः अणेव ग्राह्यः। तत्र नाम तस्यापत्यम् इत्यनेन विहितः अण नैव ग्राह्यः इति। पाणिनिः इत्यत्र तु पाणिना इत्यत्र नाम यस्मात् इञ प्रत्ययः विधीयते सः ऋष्यण एव, परन्तु सः गोत्रापत्यार्थे तस्यापत्यम् इत्यनेन एव विहितः, न तु तत्र ऋष्यन्धकवृष्णिकुरुभ्यश्च इत्यनेन विहितः। ऋष्यन्धकवृष्णिकुरुभ्यश्च इति तु इञः प्राप्तौ सत्यां तस्य अपवादत्वेन उपतिष्ठते। पणिन् इत्यस्मात् गोत्रापत्यत्वेन यदि प्रत्ययः विधातव्यः अण् तर्हि तत्र अणः अपवादः इञ नोपतिष्ठते। अतः ऋष्यन्धक इत्यादिना तत्र अण् वक्तव्यस्य अणः वक्तव्यस्य अपेक्षा नास्ति। अतः तत्र अस्माभिः तस्यापत्यम् इत्यनेन एव अण् वक्तव्यः। अतः लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणमिति कृत्वा णिक्षत्रियार्षयितो योनिरुगणियोः इत्यत्र आर्षविषयः प्रतिपदोक्तः इति कृत्वा तेन वासिष्ठः पिता वासिष्ठः पुत्रः इत्यादिष्वेव लोपः तत्र युव प्रत्ययस्य कर्तुं शक्यते। पाणिनिः इत्यत्र नैव कर्तुं शक्यते। ततः पाणिनिना प्रोक्तं पाणिनीयम् अधीते वेत्ति वा यः सः पाणिनीयः, या सा पाणिनीया इति प्रयोगद्वयं साधितं। किञ्च नागेशस्तु दीक्षितस्य एतां युक्तिं नाङ्गीकरोति। सः कथयति यत् पणिन् शब्दः पाणिनशब्दो वा ऋष्यर्थकः नास्ति। ऋष्यर्थकः नास्ति इति कृत्वैव तत्र ऋष्यन्धक इत्यादिना अणः लोपः अण् इत्यादिना अण् प्रत्ययः न भवति पणिन् इत्यस्मात्। अतः तस्यापत्यम् इति उत्सर्गेण एव तत्र नाम अण् प्रत्ययेन भाव्यम्। स च
ऋषण न इति कृत्वा ण्यक्षत्रियार्षणितयोनिलुगणयोः इत्यनेन सूत्रेण तत्र विहितस्य योवापत्यार्थकस्य प्रत्ययस्य लोपो न भवति इत्युच्यते। एवं तर्हि पाणिनिः इति रूपं सिद्धं भवति इति। ततश्च तत्र पाणिनीयम् अधीते वेत्ति वा पाणिनीयः पाणिनीया इति रूपद्वयं सिद्ध्यति। तत्रापि आक्षिप्तं यत् प्रकृते पाणिनिना प्रोक्तम् इत्यस्मिन् अर्थे पाणिनीयशब्दात् यः अण् इति प्रत्ययः प्रयुक्तः तस्य प्रोक्ता लुक् इत्यनेन लुकः का वा आवश्यकता इति तत्र उत्तरं दीयते। अपेक्षितः स्वरः न लभ्यते इत्येकं, पुनः अण्णन्तत्वात् नीपः प्रसक्तिः स्यात् तेन स्त्रियां पाणिनीयी इति अनिष्टः प्रयोगः स्यात् तन्मा भूत्। एतदर्थं प्रकृते प्रोक्ता लुक् इत्यनेन अणः लुग् वक्तव्यः इति एते विशेषाः केचन दृष्टाः। ततश्च सूत्रम् अस्माभिः आरब्धं सूत्राच्चकोपधात् इति। तस्य अर्थोऽपि दृष्टः। सूत्रवाचिनः ककारोपधात् अध्येतृवेदितृप्रत्ययस्य लुक् स्यात् इति। कुतः अयम् आरम्भः सूत्रस्य तदपि मूलकृतैव उक्तं। तत्र अप्रोक्तार्थ आरम्भः, नाम अयमारम्भः अप्रोक्तार्थः वर्तते इत्यपि तत्र अस्माभिः दृष्टम्। तत्र च सूत्रे यदुदाहरणम् उक्तं वर्तते तस्य उदाहरणस्य अस्माभिः रूपसिद्धिः नाम सिद्धिकरणम् आरब्धं वर्तते। तत्र मूले तावत् उदाहरणं प्रदत्तं, तत्र विग्रहः, उदाहरणस्य विग्रहः कृत्वा दर्शितः। 8 अध्यायाः परिमाणम् अस्य अष्टकं पाणिनेः। तद् अष्टकम् अधीते विदन्ति वा, तदष्टकम् अधीयते विदन्ति वा ये ते अष्टकाः भवन्ति इति तत्र उच्यते। तर्हि तत्र आदौ अष्टकम् इत्यस्य एव रूपसिद्धिः अस्माभिः आरब्धा आसीत्। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थम् आसीत्, अप्रोक्तार्थ आरम्भ इति अप्रोक्तार्थादपि प्रत्ययात् परस्य लुगर्थम् इत्यर्थः इति। तदनन्तरम् अष्टकम् इत्यस्य रूपसिद्धिं वक्तुम् आरब्धवान् अस्ति ससूत्रं व्याख्याता। यद्यपि विग्रहपूर्वकं रूपसिद्धेः इङ्गितं मूले तु कृतमेव अस्ति, परन्तु ससूत्रं व्याख्यात्र रूपसिद्धिः इदानीम् अग्रे उच्यमाना अस्ति। समीचीनं। तर्हि तत्र इदानीं तद्धितप्रकरणस्य अस्य 25 पाठस्य आरम्भः भवति। अतः वयम् अग्रे सरामः। कथयति नाम अष्टकम् इति शब्दस्य सिद्ध्यर्थम् अग्रे कथयति। तदस्य परिमाणम् इत्यधिकारे संख्यायाः संज्ञासङ्घसूत्राध्ययनेषु एतत् सूत्रम् अस्माभिः अग्रे पठिष्यते। किं संख्यायाः संज्ञासङ्घसूत्राध्ययनेषु इति कथयति। इति संख्यायाः अतिशदन्तायाः कन् इति, नाम तद् संख्यायाः संज्ञार्थे सङ्घार्थे सूत्राध्ययनार्थे इत्यादिषु अर्थेषु तत्र प्रत्ययाः भवन्ति इति अग्रे एकं सूत्रम् आरप्स्यते संख्यायाः संज्ञासङ्घसूत्राध्ययनेषु। तर्हि तादृशे अर्थे प्रत्ययविधायकं सूत्रं पठिष्यते। किं संख्याया अतिशदन्तायाः कन् इति। एवं खलु, यथा तस्यापत्यमिति एकः अर्थः आरब्धः,
ततः किं कुर्मः, तस्मिन् अर्थे विविधान् प्रत्ययान् पठामः। तद्वत् अयमपि कश्चन अर्थः अग्रे आरप्स्यते। कः? सङ्ख्यायाः संज्ञासङ्घसूत्राध्ययनेषु। तत्र एतेन अर्थः उक्तश्चेत् प्रत्ययः अपरेण सूत्रेण केनचन वक्ष्यते, विशिष्टः प्रत्ययः। उत्सर्गस्तु तत्रापि यथावत् प्रवृत्तिं प्राप्स्यति एव। अतः किमुच्यते, सङ्ख्याया अतिशन्तायाः कन् इति च सूत्ररूपे कन् इति, नाम सूत्ररूपे कन्, सूत्ररूपे अर्थे कन् इति उक्तं खलु। तत्र संज्ञा सङ्घ सूत्र इत्यादयः अर्थाः वर्तन्ते। तर्हि सूत्ररूपे अर्थे गम्यमाने तत्र कन् प्रत्ययः भवति इति। कस्मिन् अर्थे? तदस्य परिमाणम् इत्यस्मिन् अर्थे। सम्यक्। तत्र विग्रहः मूले कृतः एव खलु। पश्यन्तु किम्, 8 अध्यायाः परिमाणम् अस्य, अष्टकं पाणिनेः सूत्रम्। अस्य नाम अस्य सूत्रजालस्य इति। अतः तत्र कथयति व्याख्याता, तर्हि अष्टकशब्दः सिद्धः खलु। नाम तत्र 8 अध्यायाः परिमाणम् अस्य इत्यस्मिन् अर्थे अष्टन् इति शब्दात् तत्र सङ्ख्यायाः अतिशन्तायाः कन् इत्यनेन सूत्रेण कन् प्रत्ययः अष्टन् क। अष्टन् क इत्यवस्थायां यः नकारः वर्तते तस्य नकारस्य न लोपः प्रातिपदिकान्तस्य इत्यनेन सूत्रेण लोपः भवति। अतः अष्ट क इति। ततः अष्टक सुप्रत्ययः अम् पूर्वरूपम् अष्टकम् इति रूपं सिद्धं भवति। कः अर्थः? 8 परिमाणम् अस्य, 8 ते के ते इति चेत् ते अध्यायाः इत्यर्थः। सम्यक्। अग्रे व्याख्याता कथयति, अष्टकशब्दात् अध्येतृवेदितृप्रत्ययस्य अनेन लुकु इति। अध्येतृवेदितृप्रत्ययो नाम तदधीते तद्वेद इत्यनेन सूत्रेण यः प्रत्ययः प्राप्तः भवति प्रकृते। तदधीते तद्वेद इत्यस्मिन् अर्थे अण इति प्रत्ययः उत्सर्गतया प्राप्तः भवति। अतः तदधीयते तदधीयते तद् नाम तद् किं? तद् नाम तद् अष्टकं, तद् अष्टकम् अधीयते विदन्ति वा ये ते अष्टकाः इति। यथा वयं सर्वेपि अष्टकाः स्मः, वयम् अष्टकम् अधीयामहे अथवा जानीमः, विन्दामः। तर्हि तत्रुच्यते अनेन लुक्। अनेन नाम केन लुक्? सूत्राच्च कोपधात् उक्तं खलु। नाम अष्टक इति शब्दः सूत्रवाची वर्तते। अतः सूत्रवाचिनः ककारोपधात्, पुनः ककारोपधोऽपि वर्तते। अन्त्यः अल् अकारः, तस्मात् पूर्वं कः वर्णः? ककारः। अतः ककारोपधः अपि एषः अष्टक इति शब्दः वर्तते। एवं खलु। तर्हि उच्यते ककारोपधात् अध्येतृवेदितृप्रत्ययस्य लुक् स्यात्। अतः अध्येतृवेदितृप्रत्ययः यः अत्र विहितः तस्य लुक् भवति इत्यर्थः। समीचीनं। तर्हि लुकि सति तत्र किम् अवशिष्यते? अष्टक इत्येव खलु अवशिष्यते। बहुवचने जस् प्रत्यये अष्टकाः इति रूपं भवति। तत्र कथयति कोपधात् सूत्रवाचिनः परत्वादिति भावः इति। कोपधात् किं नाम पुनः पङ्क्तिं पठामः। अष्टकशब्दात् अध्येतृवेदितृप्रत्ययस्य अनेन लुक् कोपधात् सूत्रवाचिनः परत्वादिति भावः इति। कोपधात् सूत्रवाचिनः परत्वात् अर्थात् कोपधात् सूत्रवाची शब्दः कः? अष्टक। तस्मात् परत्वात् कस्य परत्वं वर्तते? अध्येतृवेदितृप्रत्ययस्य। सः कः? अण्। कस्माच्च परत्वं वर्तते? कोपधात् सूत्रवाचकः यः शब्दः अष्टक, तस्मात् परत्वम् अत्र विवक्षितं वर्तते इत्यर्थः इति भावः। सम्यक्।
ततः अग्रे कथयति सङ्ख्याप्रकृतिकादिति तत्र वार्तिकम् अस्ति। वार्तिकं किं महाभाष्यस्थं वचनम् अस्ति। वार्तिकत्वेन तु निर्देशो न दृश्यते। किमुच्यते सङ्ख्याप्रकृतिकादिति वाच्यम् इति नाम सूत्रस्य एव अर्थः अत्र पूर्तिं प्रति नीयमानः वर्तते। नाम सङ्ख्याप्रकृतिकादेव नाम यस्य प्रकृतिः, यस्य कोपधस्य शब्दस्य प्रकृतिः नाम यस्मात् प्रत्ययः विधीयते सा प्रकृतिः सा सङ्ख्याप्रकृतिः स्यात्। सङ्ख्याप्रकृतिः यस्य सः सङ्ख्याप्रकृतिकः, तस्मात् सङ्ख्याप्रकृतिकात् इति नाम सूत्रवाची शब्दः सङ्ख्याप्रकृतिकः एव स्यात्। नाम तस्य सूत्रवाचिनः शब्दस्य प्रकृतिः सङ्ख्या एव स्यात् इत्युच्यते। अतः यथा अष्टकाः इत्यत्र दृष्टमेव अस्माभिः। कथयति तत्र अर्थं कथयन्नस्ति। सूत्राच्च कोपधात् इति लुक् सङ्ख्याप्रकृतिकप्रत्ययान्तादेव परस्य भवति इत्यर्थः। एवं खलु। नेह मूले कथयति। नेह नाम अत्र नाम क्व न यत्र सङ्ख्याप्रकृतिकः शब्दः सूत्रवाचकः नास्ति इति तत्र उच्यते, प्रत्युदाह्रियते। किं महावार्तिकः इति तत्र उच्यते। महावार्तिकं नाम सूत्रम्, एकं सूत्रं वर्तते, तस्य नाम वर्तते किं महावार्तिकं। तर्हि अत्र पश्यन्तु, अत्र कथयति तदधीते वेत्ति वा महावार्तिकः इत्येव प्रयोगः भवति। यथा महावार्तिक इति शब्दः सूत्रवाचकः अस्ति, समीचीनं। तत्र च सः कोपधोऽपि अस्ति, समीचीनं। परन्तु तस्य प्रकृतिः सङ्ख्याशब्दः नास्ति। यथा अष्टका इत्यत्र कन् प्रत्ययस्य प्रकृतिः अष्टन् इति सङ्ख्यावाचकः शब्दः आसीत्, तद्वदत्र नास्ति। एवं किल। तर्हि तत्र उच्यते अत्र अणः न लुक् इति। नाम प्रकृते अणप्रत्ययस्य लुक् न भवति। नाम यः महावार्तिक इत्यस्मात् शब्दात् तदधीते तद्वेद इत्यस्मिन् अर्थे यः अण विधीयते तस्य अणः लुक् अत्र न भवति इति। अतः सः अण तथैव तिष्ठति, आदिवृद्धिः भवति। महावार्तिक अण, आदिवृद्धौ महावार्तिक ककारोत्तरवर्तिनः अकारस्य लोपः, महावार्तिक अमाहावार्तिक। सुप्रत्ययः सस्यरुत्तविसर्गे सति माहावार्तिकः इति प्रयोगः सिद्धः भवति। नाम अत्र सूत्राच्च कोपधात् इत्यस्य प्रवृत्तिः न भवति, सङ्ख्याप्रकृतिकादिति वाच्यमिति वार्तिकबलात् इत्यर्थः। भाष्ये इदं वचनं वार्तिकत्वेन स्यात् इति द्रष्टव्यं। तस्याः सङ्ख्या अपि तत्र स्यात् यदि वार्तिकत्वेन पठनं स्यात्। यदि स्यात् तर्हि अहं भाष्यं दृष्ट्वा तत्र पाठबिन्दून् यदा लेखिष्यामि तत्र वार्तिकस्य सङ्ख्यामपि निर्देक्ष्यामि। समीचीनम्। एवमेव अग्रे प्रयोगः वर्तते कालापकः इति। तर्हि तत्र कलापशब्दः यः वर्तते सोऽपि शब्दः सूत्रवाचकः खलु, वा न वा? अतः तत्र कथं विग्रहः कर्तव्यः? कलापि न प्रोक्तम् अधीते, एवं किल। इत्यस्मिन् अर्थे कलापिन् अम् इत्यस्मात् शब्दात् तेन प्रोक्तम् इत्यस्मिन् अर्थे तत्र अणप्रत्ययः भवति। कलापिन् अण, एवं खलु। अतः तत्र कलापिनोण इत्यस्मिन् सूत्रे एकं दीर्घं वार्तिकम् अग्रे पठिष्यते अस्माभिः। नान्तस्य टिलोपे सब्रह्मचारी पीठसरपिकलापि इत्यादिना। तेन टिलोपः भवति। नाम कलापिन् इत्यत्र यः इन् इति अस्ति तस्य टेः लोपः भवति। कलाप अ कलाप इति सिद्ध्यति। आदिवृद्धिः अपि भवति कालाप इति। तर्हि कालापम् अधीते वेत्ति वा इत्यस्मिन् अर्थे तत्र कालाप इति शब्दात्
तदेव गोत्रचरणाद् वुञ् इत्यस्मात् सूत्रात् वुञ् प्रत्ययः भवति। ततः कालाप वु तस्य अकादेशः कालाप अक कालापक इति सिद्धं भवति। ततः परं कालापकम् अधीते वेत्ति वा इत्यस्मिन् अर्थे तत्र अणप्रत्ययः भवति। कस्मात्? कालापक इत्यस्मात् शब्दात् इति। अस्मिन् विषये यद्यपि व्याख्यात्रा किमपि न उक्तं वर्तते, परन्तु अस्माभिः अग्रे पठिष्यते, अतः सामान्येन अत्र कालापक इति शब्दस्य रूपसिद्धिः उक्ता। नाम सूत्रमत्र नाम कालापक इति शब्दात् प्रकृते अणप्रत्ययः भवति इत्यर्थः। यतः कलापिना प्रोक्तं कालापकम् इति खलु अस्माभिः साधितं, तर्हि तत् कालापकम् अधीते वेत्ति वा यः सः कालापकः इति भवति। तर्हि कालापक इत्यस्मात् शब्दात् अणप्रत्ययः यः तस्य अणप्रत्ययस्य लुक् न भवति। पर्जन्यवल्लक्षणप्रत्यय आदिवृद्धिः कालापक अलोपः कालापक कालापक इत्येव आयाति। सुप्रत्यये सस्यऋत्वे विसर्गे सति कालापकः इति रूपं तत्र सिद्धं भवति इति। नाम विषयः कः? नाम अत्रत्यः मुख्यः विषयः कः? नाम संख्याप्रकृतिकत्वं प्रकृते तत्र तस्य शब्दस्य नास्ति, यस्मात् शब्दात् अस्माभिः तत्र तदधीते तद्वेद इत्यस्मिन् सूत्रे अणप्रत्ययः क्रियते इत्यर्थः। अतः कालापकसुप्रत्ययः सस्यऋत्वविसर्गे सति कालापकः इति प्रयोगः अपि सिद्धः भवति इति कश्चन विशेषः प्रकृते वर्तते। समीचीनम्। कालापक इति शब्दस्य विषये तु इतोपि अस्माभिः अग्रे कलापिनोण् इत्यत्र पठिष्यते खलु। तच्च अग्रे एव ज्ञास्यते इति। सूत्राच्च कोपधात् इति सूत्रस्थः विषयः सम्पन्नतां गतः। अधुना वयम् अग्रिमं सूत्रं प्रति प्रविशामः। तत्र अग्रिमं सूत्रं भवति अन्तिमं च सूत्रम् अस्य रक्ताद्यर्थकप्रकरणस्य भवति। तत्र सूत्रम् एवं छन्दो ब्राह्मणानि च तद्विषयाणि इति। तत्र पदच्छेदः द्रष्टव्यः। छन्दो ब्राह्मणानि इति एकं पदं वर्तते। तस्मिन् पदे प्रथमा विभक्तिः अस्ति, बहुवचनं च अस्ति। समीचीनम्। ततः द्वितीयं पदं तत्र भवति च इति अव्ययपदं भवति। ततः तृतीयं पदं तत्र भवति तद्विषयाणि इति। तद्विषयाणि इत्यत्रापि प्रथमाविभक्तेः बहुवचनम् एव अस्ति। अतः तत्र छन्दोब्राह्मणानि इत्यस्य विग्रहः कर्तव्यः। समस्तपदं तद्। अतः तत्र उच्यते किं छन्दांसि च ब्राह्मणानि च इति छन्दोब्राह्मणानि इति। प्रकृते इतरेतरयोगद्वन्द्वः वर्तते। समीचीनं। ब्राह्मणानि अर्थात् ब्राह्मणग्रन्थाः एवं खलु। एवं तर्हि एवम् उक्त्वा ततः परं तत्र उच्यते तद्विषयाणि इत्यत्रापि विग्रहः द्रष्टव्यः। सः विषयः येषां तानि तद्विषयाणि बहुव्रीहि। सः नाम कः? अध्येतृवेदितृप्रत्ययः विषयः अस्ति। येषां तानि तद्विषयाणि तानि कानि छन्दोब्राह्मणानि इत्यनयोः परस्परं तत्र कश्चन सम्बन्धो वर्तते इति। सम्यक्। प्रकृते प्रोक्ताल्लुक् इत्यस्मात् सूत्रात् प्रोक्तात् तदधीते तद्वेद इति समग्रमपि सूत्रं
ज्ञाप्रातिपदिकात् इति च अत्र अनुवर्तते। अतः वयम् इदानीम् अस्य सूत्रस्य तत्र अर्थं द्रक्ष्यामः, किमुच्यते एतेन सूत्रेण। व्याख्यातारमादौ पश्यामः। कथयति छन्दांसि मन्त्राः। तत्र छन्दोब्राह्मणानि इत्युक्तं खलु, तर्हि कानि छन्दांसि कानि च ब्राह्मणानि तद्विषये आदौ स्पष्टतां कुर्वन्नस्ति। छन्दांसि मन्त्राः ब्राह्मणानि विधिवाक्यानि इति। एवं खलु, विधिवाक्यानि नाम येषु विधानं किमपि भवति तादृशाः ग्रन्थाः ब्राह्मणानि इति उच्यन्ते। वेदविधिवाक्यानि एव तत्र भवन्ति। उच्यते तेषां द्वन्द्वः इति। नाम मन्त्राः ये सन्ति अपि च विधिवाक्यानि यानि सन्ति तेषां द्वन्द्वः अत्र उक्तः अस्ति छन्दो ब्राह्मणानि इति। कथयति वेद इति यावत्, नाम वेदः एव इति एषः प्रतिपादयति। कुतः अग्रे कथयति मन्त्रब्राह्मणयोर्वेदनामधेयम् इति स्मरणात्। नाम मन्त्रः अपि च ब्राह्मणग्रन्थाः ये भवन्ति तयोः वेद इति नाम भवति इति। तत्र ब्राह्मणग्रन्थाः वेदस्यैव व्याख्यानपराः ग्रन्थाः भवन्ति इति कृत्वा तत्र वैदिकक्षेत्रकोटौ अन्तर्भाव्यन्ते, न तु साक्षात् वेदरूपाः एव। वेदास्तु चत्वारः एव इत्यपि अत्र विवेकः कर्तव्यः। अन्यथा वेदानां 5 वा 6 वा अथवा तत् यावन्तः ब्राह्मणग्रन्थाः सन्ति तावत् सङ्ख्याकाः वेदाः स्युः इति आपत्तिः स्यात् इति। अस्मिन् विषये बहुविधानि मतानि सन्ति। केचन ब्राह्मण आरण्यकादीन् ग्रन्थान् अपि अयमपि शुद्धः वेदः एव इति मन्वते, परन्तु केचन नैव एतेषां कर्तृत्वात् नाम पौरुषेयत्वात् एतेषां वेदत्वं न सम्भवति इति केषाञ्चन मतं वर्तते। भवतु, तेषां मतम् अस्माभिः गृहीत्वा तत्र विचारः कर्तुं शक्यः कस्य मते स्वारस्यं वर्तते इति। सद्यः तु एतस्य व्याख्यातुः अनुरोधेन ब्राह्मणाः अपि नाम विधिवाक्यानि अपि वेदरूपाणि एव, अतः उक्तवान् सः वेद इति यावत् इति उक्तवान् स्पष्टतया। भवतु, नाम इति स्मरणात्, नाम एवं रीत्या स्मृतिवचनानि भवन्ति इति। तत्र उच्यते प्रोक्ताल्लुक् इत्यतः प्रोक्तादित्येन वर्तते। प्रथमा बहुवचने विपरिणम्यते, नाम प्रोक्तात् इति प्रकृते आगच्छति तदा तस्य प्रथमा बहुवचनरूपेण विपरिणामः अर्थात् परिवर्तनं भवति इत्यर्थः। ततः प्रोक्तप्रत्ययान्तानि इति लभ्यन्ते इति। एवं खलु, नाम प्रोक्तप्रत्ययान्तानि यदि बहुवचनेन विपरिणामः भवति, कस्य प्रोक्तात् इति यः आगच्छति अर्थात् प्रोक्तेभ्यः इति यदि तत्र सूत्रार्थः विवक्षणीयः, नाम इति तस्य बहुवचनत्वेन यदि विवक्षा अत्र कर्तव्या, तर्हि प्रोक्तप्रत्ययान्तानि इति तत्र अस्माभिः अर्थः अवगन्तव्यः। तदाह छन्दांसि इत्यादिना इति मूले सूत्रार्थः उक्तः खलु। छन्दांसि ब्राह्मणानि च प्रोक्तप्रत्ययान्तानि तद्विषयाणि न स्युः इति उच्यते। एवं किल। तर्हि तत्र छन्दांसि एवमुक्तं खलु, नाम सूत्रात् छन्दांसि ब्राह्मणानि च, पश्यन्तु पार्थक्येन उच्यते। छन्दांसि नाम पृथक्, ब्राह्मणानि नाम पृथक्। एतादृशव्यवहारेणापि ज्ञायते ब्राह्मणग्रन्थाः पृथक्, वेदग्रन्थाः पृथक्, अर्थात् छन्दः नाम वेदः पृथक्। अन्यथा ब्राह्मणग्रन्थस्य ग्रहणस्य प्रकृते प्रयोजनमेव किमपि न। अतः वेदे ब्राह्मणे च अस्ति कश्चन भेदः। सम्यक्, वेदः न ब्राह्मणग्रन्थाः, ब्राह्मणग्रन्थः न च वेदः इति तत्र बहुविधैः प्रमाणैः साध्यते अपि विद्वद्भिः। भवतु नाम, तर्हि किमुक्तं छन्दांसि ब्राह्मणानि च
प्रोक्तप्रत्ययान्तानि तद्विषयाणि स्युः इति। नाम यः प्रत्ययः प्रोक्तार्थे विहितः भवति तादृशप्रोक्तप्रत्ययान्तानि तद्विषयाणि च भवन्ति इति। नाम तद्विषययुक्तानि भवन्ति इत्यर्थः। तद् उदाहरणेषु इतोपि स्पष्टता अस्माकं भविष्यति। सम्यक्। तर्हि तत्र उच्यते तद्विषयाणि इत्यत्र तच्छब्देन अध्येतृवेतृप्रत्ययाः विवक्षिताः इति। तद्विषयाणि इत्यत्र सूत्रे तद्विषयाणि इति उक्तं खलु, तस्य विग्रहः कथं कृतः आसीत् अस्माभिः स्मर्यते किल। सः विषयः येषां केषां न कः विषयः वेदितृप्रत्ययः विषयः येषाम् एवं किल। इत्येवं रीत्या विग्रहः कृतः वर्तते। अतः एव किमुक्तं तद्विषयाणि इत्यत्र तच्छब्देन वेदितृप्रत्ययाः विवक्षिताः इति। नाम तदधीते तद्वेद इत्यस्मिन् अर्थे यः अथवा ये प्रत्ययाः क्रियन्ते ते तैर्विषयः अविनाभावः येषां तदा तद्विषयाणि इति। नाम प्रकृते विषयः इत्यनेन अविनाभावः इति लक्ष्यते। विना इत्यस्य भावः विनाभावः, अविनाभावः विनाभावः। नाम तद्विना इति न भवति। नाम तत्सहितत्वं तत्साहित्यमेव तत्र विवक्ष्यते। तत्र तद्विषयाणि इत्यनेन शब्देन किं ग्राह्यम् इति अस्ति अत्र विचार्यमाणम्। एवं खलु। तर्हि तद्विषयाणि नाम तच्छब्देन तद्विषयाणि इत्यत्र नाम तेषां सः विषयः येषां। तर्हि सः कः नाम तदधीते तद्वेदः इति यः विषयः वर्तते, तदधीते तद्वेदः इति यः अर्थः वर्तते, सः अर्थः विषयः येषाम्। अतः अविनाभावः येषां नाम तेन सह अविनाभावः, केन सह तदधीते तद्वेद इत्यनेन सह। नाम तस्य तदधीते तद्वेद इत्यस्मिन् अर्थे यदि प्रत्ययः अस्ति तस्य लोपः जातश्चेदपि तस्य अर्थः तत्र तिष्ठत्येव। तस्य अर्थं विना छन्दोब्राह्मणानि नैव प्रयुज्यन्ते इत्यर्थः। एवं खलु। नाम प्रोक्तप्रत्ययान्तानि छन्दांसि ब्राह्मणानि च तद्विषयाण्येव भवन्ति। अर्थात् अध्येतृ वेदितृ प्रत्ययविषयाणि एव भवन्ति इत्यर्थः। इति विशेषः अग्रे उदाहरणेषु स्पष्टः भविष्यति। अग्रे कथयति स्पष्टं करोति विषयम्। अध्येतृवेदितृप्रत्ययसंयुक्तान्येव स्युः इति। नाम अध्येतृवेदितृप्रत्ययसंयुक्तानि एव इमानि प्रयुज्यन्ते। लुकः विषयः नास्ति अत्र। लुकः विषयः नाम प्रकृते अध्येतृवेदितृप्रत्ययसंयुक्तत्वेन एव एतेषां प्रयोगः भवति इति। नाम तद्विना एतेषां प्रयोगः एव न भवति इति अर्थः वर्तते सूत्रस्य। फलितमाह नाम सूत्रार्थं दृष्ट्वा इदानीं विषयः स्पष्टः भविष्यति। अध्येतृवेदितृप्रत्ययं विना न प्रयोज्यानि इत्यर्थः। नाम सूत्रार्थम् उक्त्वा मूले किम् उक्तवान्? छन्दांसि ब्राह्मणानि च। छन्दांसि कानि भवन्ति, ब्राह्मणानि कानि भवन्ति इति पूर्वमुक्तमेव। प्रोक्तप्रत्ययान्तानि तद्विषयाणि स्युः इति। नाम प्रोक्तप्रत्ययान्तानि यानि भवन्ति तानि तद्विषयाणि नाम तदधीते तद्वेद इति विषयाणि एव तानि प्रोक्तप्रत्ययान्तानि भवन्ति इति। स्पष्टतार्थम् अग्रे उक्तम् अध्येतृवेदितृप्रत्ययं विना न प्रयोज्यानि इति। नाम प्रोक्तप्रत्ययान्तानि अपि इमानि छन्दो ब्राह्मणानि
अध्येतृ वेदितृ प्रत्ययं विना न प्रयुज्यन्ते नाम एतद्वाचकाः शब्दाः इत्यर्थः। नाम अध्येतृ वेदितृ प्रत्ययसहितानि एव एतेषां सहितानाम् एतेषां प्रयोगः भवति, तद्विना एतेषां प्रयोगः एव नास्ति इत्यर्थः। तत्र एकम् उदाहरति, यथा तत्र आदौ कथयति, पाणिनिना प्रोक्तं पाणिनीयं व्याकरणं समीचीनं। पाणिनीयाः तदध्येतारः वेदितारः वा इतिवत् अध्येतृप्रत्ययं विनापि प्रयोगे प्राप्ते नियमार्थम् इदम् इति। एवं किल? पाणिनिना प्रोक्तं पाणिनीयम् इत्यत्र प्रोक्तार्थः अस्ति खलु, पठितः खलु पूर्वम् अस्माभिः प्रोक्तार्थः। सः प्रोक्तार्थः अत्र अस्ति। तर्हि प्रकृते तदधीते तद्वेद इति अर्थः नास्ति। क्व? पाणिनिना प्रोक्तं पाणिनीयम् इत्यत्र। एवं खलु? तदधीते तद्वेद इति अर्थः अत्र नास्ति, तथापि अस्य पाणिनीयम् इत्यस्य पृथक्तया प्रयोगः भवति। एवं खलु? आम्, यदा वयं तदधीते तद्वेद इत्यस्मिन् अर्थे यः प्रत्ययः भवति, तस्य प्रत्ययस्य यदा अत्र विधानं कुर्मः तदापि प्रयोगः भवत्येव। अर्थात् पाणिनीयाः नाम पाणिनीयम् अधीयते विदन्ति वा ते पाणिनीयाः इति खलु उपयुज्यते। अर्थात् प्रोक्तप्रत्ययान्तस्यापि पाणिनीयशब्दस्य पाणिनीयम् इति व्यवहारः भवति। पाणिनीय इति प्रोक्तप्रत्ययान्तस्य तदधीते तद्वेद इति अर्थे अपि प्रयोगः भवति, तस्य प्रत्ययस्य विधानेन। अतः पाणिनीयम् इत्यपि प्रयोगः, पाणिनीयम् अधीते वेत्ति वा, पाणिनीयः पाणिनीया वा इत्यपि प्रयोगः भवति। तादृशः प्रयोगः परन्तु अत्र न भवति। अत्र नाम क्व? छन्दोब्राह्मणानि इति तत्र स्पष्टम् उक्तं, पश्यन्तु। छन्दांसि ब्राह्मणानि च प्रोक्तप्रत्ययान्तानि तद्विषयाणि स्युः। अर्थात् अध्येतृवेदितृप्रत्ययं विना न प्रयुज्यन्ते इति। यथा अध्येतृवेदितृप्रत्ययं विना पाणिनिना प्रोक्तं पाणिनीयम् इति प्रयुज्यते, तद्वत् छन्दोब्राह्मणानि न। येषां प्रयोगस्तु वेदितृप्रत्ययेन सह एव भविष्यति, तद्विना एतेषां प्रयोगः एव न भवति इति। अतः किमुक्तवान्? इतिवत् नाम पाणिनीयं पाणिनीयः पाणिनीया इत्यादिवत् अध्येतृप्रत्ययं विनापि प्रयोगे प्राप्ते नियमार्थम् इदम्। सः नियमः कः? तदेव नाम अध्येतृवेदितृप्रत्ययं विना एतेषां प्रयोगः एव न भवति इत्यर्थः। तर्हि तत्र उदाहरति, कठेन प्रोक्तम् अधीयते कठाः इति। एवं खलु? तत्र उदाह्रियते, कठेन प्रोक्तम् अधीयते इत्यर्थे कठा इति उदाहरणमिति भावः इति कथयति व्याख्याता। नाम इदम् उदाहरणं भवति इति। तदुपपादयति, नाम तस्य उपपत्तिम् अथवा कथं सिद्ध्यति तद् कथयति अग्रे। किं? वैशम्पायनयति, मूले उक्तं वैशम्पायनान्तेवासित्वाण्णिनिः इत्युच्यते। अर्थात् कथयति व्याख्याता, कठेन प्रोक्तम् इत्यर्थे तेन प्रोक्तम् इत्यणपवादः वैशम्पायनान्तेवासिभ्यश्च इति णिनिः इत्यर्थः इति। तेन प्रोक्तम् इत्यस्मिन् अर्थे प्रकृते अणः अपवादः प्राप्तः भवति। कः? णिनि प्रत्ययः। तत्र उच्यते तस्य कठचरका लुक् इत्यनेन लुक् भवति। नाम प्रोक्तार्थे विहितः यः प्रत्ययः तस्य कठचरकाल् इत्यनेन तस्य णिनेः लुक् भवति। तदेव व्याख्याता कथयति तस्येति। नाम णिनेः कठचरकाल् लुक् इत्यनेन लुगित्यर्थः, तेन लुक् भवति इत्यर्थः। सम्यक्। तर्हि किम् अवशिष्टं? कठम्। अर्थात् कठेन प्रोक्तं किं भवति? कठम्। अतः अग्रे उच्यते एवञ्च कठेन प्रोक्तः वेदभागः कठ इति स्थितं। वेदभागश्चेत् कठः, कठेन प्रोक्तः वेदभागः कठः इत्युच्यते इति स्थितं। नाम एवं रीत्या तत्र
ज्ञायते। ततः अण्, तर्हि तादृशात् प्रोक्तान्तात् अण् उच्यते। कस्मिन् अर्थे? कथम् अधीते वेत्ति वा, अथवा कथम् अधीयते विदन्ति वा ते कथाः। तदेव मूले उक्तं ततो अण् इति कथ्यते। तस्मात् लुप्तप्रोक्तप्रत्ययात् कठशब्दात् तदधीते तद्वेद इत्यस्मिन् अर्थे अण् प्रत्ययः भवति। कथयति तस्य प्रोक्तात् लुक् इति। तस्य प्रोक्तात् लुक् नाम प्रोक्तात् लुक् इति सूत्रं यत् पूर्वं पठ्यते तेन लुक् भवति, अर्थात् उच्यते अध्येतृणः प्रोक्तात् लुक् इति लुक् इत्यर्थः। प्रोक्तात् लुक् इत्यनेन तस्य लुक् भवति इति कथयति। तथा च कठेन प्रोक्तम् अधीयते कठाः इत्येवं कठशब्दस्य लुप्तप्रोक्तप्रत्यान्तस्य अध्येतृणा सहैव प्रयोगार्हता, न तु तेन विना केवलप्रोक्तप्रत्यान्तस्य इति भावः। अवगतो विषयः। नाम प्रकृते तदधीते तद्वेद इत्यस्यापि अन्ते यद्यपि वयं लोपं कुर्मः, परन्तु तत्र कठेन प्रोक्तम् अधीयते कठाः इत्यस्मिन् अर्थे यः कठशब्दः अस्माभिः साधितः तत्र प्रोक्तार्थस्यापि लुक् कृतः खलु। केन? कठचरका लुक् इति अग्रे पठिष्यमाणेन सूत्रेण लुक् कृतः खलु। अतः तादृशलुप्तप्रोक्तप्रत्ययान्तस्य तदधीते तद्वेद इत्यस्मिन् अर्थे यः अणविहितः तेन अणा सहैव प्रयोगार्हता, नाम तादृश अणा सह एव तस्य प्रयोगः भवति इति, न तु तेन विना। अणा विना तादृश नाम तदधीते तद्वेद इति अर्थे यः अणविहितः तम् अणं विना नाम अस्य प्रयोगः न भवति। छन्दोब्राह्मणानां प्रोक्तान्तानां केवलं प्रयोगः न भवति। छन्दोवाचकानाम् अथवा ब्राह्मणवाचकानां शब्दानां केवलं प्रोक्तप्रत्ययान्तानामेव प्रयोगः न कर्तुं शक्यते। यथा पाणिनिना प्रोक्तं पाणिनीयम् इति प्रयोगः क्रियते, तद्वत् कठेन प्रोक्तं कठाः इति, कठेन प्रोक्तम् अधीयते कठाः इति, नाम कठेन प्रोक्तं कठः इति प्रयोक्तुं न शक्यते इति। सः प्रयोगः एव न भवति अनयोः विषये इति अर्थः। कथयति न तु तेन विना केवलप्रत्ययान्तस्य, केवलप्रोक्तप्रत्ययान्तस्य इति भावः। अतः केवलप्रोक्तप्रत्ययान्तस्य तत्र छन्दोवाचकस्य ब्राह्मणवाचकस्य वा प्रयोगः न भवति। तस्य प्रयोगः कर्तव्यश्चेत् अध्येतृणा सहैव तस्य प्रयोगः भवति इति स्पष्टता अस्माभिः कर्तव्या सर्वदा अपि। तदर्थमेव अयं सूत्रारम्भः इति। एवं खलु। तत्र वृत्तौ अन्यानि अपि उदाहरणानि सन्ति। तित्तिरिणा प्रोक्तं छन्दः अधीयते तैत्तिरीयाः, वरतन्तुना प्रोक्तं छन्दः अधीयते वारतन्तवीयाः। एवं ब्राह्मणेषु अपि उदाहरणानि दत्तानि सन्ति तत्र। ताण्डिनः, भाल्लविनः, शाट्यायिनः, ऐतरेयिणः, एवं रीत्या ब्राह्मणपक्षे अपि उदाहरणानि दत्तानि वर्तन्ते। प्रकृते तु एकमेव उदाहरणं प्रदत्तम्। अधिकानाम् उदाहरणानां दर्शनाय वृत्तिग्रन्थम् उद्घाट्य द्रक्ष्यामः यदि, तत्रापि स्पष्टता अस्माकं भवति। एवञ्च अस्य सूत्रस्य अध्ययनेन नाम पठनेन अस्माभिः ज्ञातं छन्दोवाचकात् शब्दात् ब्राह्मणवाचकात् शब्दात् च यः प्रोक्तार्थे अणविहितः भवति अथवा प्रोक्तार्थः यः प्रत्ययः भवति तस्य प्रयोगः तदधीते वेदः इति अर्थे यः प्रत्ययः विधीयते तं प्रत्ययं विना स्वतन्त्रः प्रयोगः न भवति। यथा पाणिना प्रोक्तं पाणिनीयम् इत्यपि प्रयोगः भवति, पाणिनीयम् अधीते वेत्ति वा इति पाणिनीयः इत्यपि प्रयोगः भवति। तद्वत् प्रकृते कठेन प्रोक्तम् इत्यस्मिन् प्रयोगः एव नास्ति, परन्तु कठेन प्रोक्तम् अधीयते ये ते कठाः इत्येव प्रयोगः भवति इति अस्माभिः अत्र सूत्रस्य अस्य स्वारस्यम् एतावता ज्ञातम्। अत्रत्यः अभिप्रायश्च अस्माभिः स्पष्टतया अवगतः इति
एतावान् विशेषः एतत् सूत्रगतः भवति। एवञ्च मित्राणि, एतेन सूत्रेण एव तत्र अस्माकं रक्ताद्यर्थकप्रकरणस्यापि अत्र सम्पन्नता भवति। रक्ताद्यर्थकप्रकरणस्य अन्तिमः एषः पाठः, 25 पाठः प्रवृत्तः। 25 पाठेषु अथवा 25 होरासु अस्माभिः तद्धितस्य तृतीयम् इदं प्रकरणं रक्ताद्यर्थकप्रकरणं तत्र पठितम्। अस्य प्रकरणस्य अस्माभिः स्पष्टता कृता। अत्र बहुविधाः विशेषाः अस्माभिः एतत् प्रकरणव्याजेन ज्ञाताः। बहवः अर्थाश्च नैकाः विभिन्नाः अर्थाः। तेन रक्तं रागात् इति तु अस्य प्रथमः अर्थः, अतः रक्ताद्यर्थक इति अस्य नाम। परन्तु अत्र सास्य देवता दृष्टं साम इत्यतः आरभ्य एतावत् पर्यन्तम् अस्माभिः बहवः अर्थाः पठिताः। सम्यक्। अग्रिमपाठे वयम् इदानीं तदेव चातुरर्थिकप्रकरणं पठिष्यामः। चातुरर्थिकप्रकरणस्य विषयमादाय उपस्थिताः भवामः। तावत्पर्यन्तं वयं अद्यतनपाठस्य अत्रैव उपसंहरणं कृत्वा अत्रैव विरामं दद्मः अद्यतनपाठाय। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः।